अष्टत्रिंशः सर्गः सर्गं 38 वायसवृत्तान्तकथनम्। ततः स कपिशार्दूलः तेन वाक्येन हर्षितः सीतामुवाच तत् श्रुत्वा वाक्यं वाक्यविशारदः युक्तरूपं त्वया देवी भाषितं शुभदर्शने सदृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीत्वन्न तु समर्थं हि सागरं व्यतिवर्तितुं मामधिष्ठाय विस्तीर्णं शतयोजनमायतं द्वितीयं कारणं यच्च ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संस्पर्शमिति जानकी एतत्ते देवि सदृशं पत्न्यास्तस्य महात्मनः काह्यन्या त्वामृते देवी ब्रूयात् वचनमीदृशं श्रोष्यते चैव काकुत्स्थः सर्वं निरवशेषतः चेष्टितं यत्त्वया देवी भाषितं मम चाग्रतः कारणैर्बहुभिर्देवी रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत्समुदीरितं लङ्काया दुष्प्रवेशत्वात् दुस्तरत्वान्महोदधेः सामर्थ्यादात्मनश्चैव मयैतत्समुदीरितम् इच्छामि त्वां समानेतुम् अथैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यतैतदुदाहृतम् यदि नोत्सहसे यातुं मया सार्धमनिन्दिते अभिज्ञानं प्रयच्छ त्वं जानीयात् राघवो हि यत् एवमुक्त्वा हनुमता सीता सुरसुतोपमा उवाच वचनं मन्दं बाष्पप्रग्रथिताक्षरम् इदं श्रेष्ठमभिज्ञानं ब्रूयास्त्वं तु मम प्रियं शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्या ह्यदूरतः तस्योपवनहण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्ना तवाङ्के समुपाविशम् ततो मांससमायुक्तो वायसः पर्यतुण्डयत् तमहं लोष्टमुद्यम्य वारयामि स्म वायसं धारयन् स च मां काकः तत्रैव परिलीयते न चाप्युपारमन्मांसात् भक्षार्ती बलिभोजनः उत्कर्षन्त्याञ्च रशनां क्रुद्धाया मयि पक्षिणी स्रस्यमाने च वसने ततो दृष्टा त्वया ह्यहं त्वयापहसिता चाहं क्रुद्धा संलज्जिता तदा भक्षक्रुद्धेन काकेन दारिता त्वामुपागता आसीनस्य चित्ते श्रान्ता पुनरुत्सङ्गमाविशं क्रुध्यन्ती च प्रहृष्टेन त्वयाहं परिसान्त्विता बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति लक्षिताहं त्वया नाथ वायसेन प्रकोपिता परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरं पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः स तत्र पुनरेवाथ वायसः समुपागमत् ततः सुप्तप्रबुद्धां मां रामस्य अङ्गात् समुत्थितां वायसः सहसागम्य विददारस्तनान्तरे पुनः पुनरथोत्पत्य विददार समाम्भृशं ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुभिः स मां दृष्ट्वा महाबाहुः वितुन्नांस्तनयोस्तदा आशीविषयिव क्रुद्धः श्वसन् वाक्यमभाषत केन तेनागनासोरु विक्षतं वैस्तनान्तरं कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तं वै वायसं समुदैक्षत नखैः सरुधिरैस्तीक्ष्णैः मामेवाभिमुखं स्थितं पुत्रः किल सशक्रस्य वायसः पतताम्बरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरां मतिं मतिमताम्बरः सदर्भं संस्तरात् गृह्य ब्राह्मेणास्त्रेण योजयत् सदीप्त इव कालाग्निः जज्ज्वालाभिमुखो द्विजम्
सतं प्रदीप्तं चिक्षेप दर्भं तं वायसं प्रति ततस्तं वायसं दर्भः सोऽम्बरेऽनुजगामः अनुसृप्तस्तदा काको जगाम विविधाङ्गतिं लोककाम इमं लोकं सर्वं वै विचचारः सपित्रा च परित्यक्तः सर्वैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः सतं निपतितं भूमौ शरण्यः शरणागतं वधार्हमपि काकुत्स्थः कृपया पर्यपालयत् परिद्यूनं विषण्णं च सतमायान्तमब्रवीत् मोघं कर्तुं न शक्यं तु ब्राह्ममस्त्रं तदुच्यताम् ततस्तस्याक्षिकाकस्य हिनस्ति स्म सदक्षिणं दत्त्वा सदक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयं मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितं कस्माद्यो मां हरत्वत्तः क्षमसे तं महीपते सकुरुष्व महोत्साहः कृपां मयि नरर्षभ त्वया नाथवती नाथ ह्यनाथा इव दृश्यते आनृशंस्यं परो धर्मः त्वत्त एव मया श्रुतः जानामि त्वां महावीर्यं महोत्साहं महाबलम् अपारपारमक्षोभ्यं गाम्भीर्यात् सागरोपमं भर्तारं स समुद्राय धरण्या वासवोपमम् एवमस्त्रविदां श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रं रक्षस्सु न योजयसि राघव न नागानापि गन्धर्वा नासुरा न मरुद्गणाः रामस्य समरे वेगं शक्ताः प्रतिसमाधितुं तस्य वीर्यवतः कश्चित् यद्यस्ति मयि सम्भ्रमः किमर्थं न शरैस्तीक्ष्णैः क्षयं नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न मां वीरः परित्राति महाबलः यदि तौ पुरुषव्याघ्रौ वाय्वग्निसमतेजसौ सुराणामपि दुर्दर्शौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चित् महदस्ति न संशयः समर्थावपि तौ यन्मां नावेक्षेते परन्तपौ वैदेह्या वचनं श्रुत्वा कर्णं साश्रुभाषितम् अथाब्रवीन्महातेजा हनुमान् मारुतात्मजः त्वच्चोकविमुखो रामो देवि सत्येन मे शपे रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तमनिन्दिते तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवं राघवस्त्वां विशालाक्षी नेष्यति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः इत्युक्तवती तस्मिंश्च सीतासुरसुतोपमा कौसल्यालोकभर्तारं सुषुवेयं मनस्विनी तं ममार्थे सुखं पृच्छ शिरसा चाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभं पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामं सुमित्रायेण सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन् वने सिंहस्कन्दो महाबाहुः मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मां समाचरन् ह्रियमाणां तदा वीरो न तु मां वेद लक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रः प्रियश्रेष्ठः सदृशश्वशुरस्य मे
मत्तः प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो धुर्यस्यान्तु तामुद्वहति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत् सममार्थाय कुशलं वक्तव्यो वचनान् मम मृदुर्नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम राघवस्त्वत्समारम्भान् मयि यत्नपरो भवेत् इदं ब्रूयाच्च मे नाथं शूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासान्न जीवेयं सत्येनाहं ब्रवीमि ते रावणेनोपरुद्धां मां निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वं पातालादिवक्ष कौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास न ह्यस्य प्राभवद्भुजः मणिरत्नं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वतस्थितः हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेन गतो रामं शरीरेण तु विष्ठितः मणिवरमुपगृह्य तं महार्हं जनकनृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमं प्रपेदे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 38 सर्गः।